अद्य सिद्धान्तकौमुद्याः हलन्तपुल्लिङ्गप्रकरणे अष्टमः पाठः सेप्टेम्बर् मासस्य द्वादशः दिनाङ्कः येनाक्षरसमां नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् मुनित्रयं नमः व्याकरण सिद्धांत कौमुदीयं विरच्यते हलंत पुल्लिंग प्रकरणे नकारांताः पुल्लिंगाः अधीयन्ते तत्र गत सप्ताहे नकारांत पुल्लिंगः प्रतिदिवन शब्दः आसीत् आदौ राजन् शब्दः अधीतः नकारान्तपुल्लिङ्गेषु साधारणशब्दः ततः प्रतिदिवन् तत्र को विशेषः राजन् शब्दात् यत्र शब्दे विशेषः भवति तत्रैव अस्माभिः अवधानं दातव्यं भवति कः विशेषः इति चेत् शसादिषु अजादिषु विभक्तिषु अल्लोपे कृते अर्थात् भसंज्ञायां सत्याम् अल्लोपो नः इत्यनेन अल्लोपः भवति तत्तु अल्लोपस्तु राजन् शब्देऽपि भवति अल्लोपे कृते हलिच इत्यनेन उपधादीर्घः अत्र विशेषः प्रतिदिव न अस् इति स्थिते दीर्घे कृते प्रतिदीव्नस् इति भवति ऋत्वसर्गयोः कृतयोः प्रतिदीव्नः प्रतिदीव्ना प्रतिदिवभ्यां प्रतिदिवभिः हलादिषु प्रत्ययेषु नकारस्य लोपः ह्रस्वश्च श्रूयते अजादिषु प्रत्ययेषु अकारस्य लोपः हलिच इत्यनेन उपधादीर्घश्च स एव अस्य शब्दस्य विशेषः ततः नकारान्तः पुल्लिङ्गः यज्वन् शब्दः यज्वन् शब्दे पुनः शसादिषु अजादिषु विभक्तिषु न संयोगाद् वमन्तात् इति सूत्रेण अल्लोपः निषिध्यते व म वकारान्तमकारान्तसंयोगात् परस्य अन् इत्यस्य अकारस्य लोपो न भवति ज व यज्वन् इत्यत्र जकारवकारयोः संयोगः अस्ति वकारान्तसंयोगः तस्मात् परः अन् तस्य अनः अकारस्य लोपो न भवति इति निषेधात् यज्वन् अस् इति स्थिते न लोप अल्लोपाभावे यज्वनः यज्वना यज्वभ्यां सर्वत्र अकारः श्रूयते हलादिषु विभक्तिषु नकारस्य लोपः अजादिषु विभक्तिषु तु नकारोऽपि श्रूयते इति विशेषः एवमेव ब्रह्मन् शब्दः अत्र मकारान्तसंयोगः ब्र हकारमकारयोः संयोगः ततः परः अन् तत्रापि अल्लोपनिषेधः तेन ब्रह्मणः ब्रह्मणा ब्रह्मभ्याम् इत्यादीनि रूपाणि इति अग्रे नकारान्तः पुल्लिङ्गः वृत्रहन् शब्दः वृत्रं हतवान् इत्यर्थे वृत्र इत्युपपदात् परस्य हन् धातोः क्विप् प्रत्ययः क्रियते क्विप् प्रत्ययः सर्वापहारी लोपः वृत्रहन् इति प्रातिपदिकम् तत्र को विशेषः सर्वनामस्थानेषु इन्हन् पूषार्यम्णां शौ वस्तुतः पूर्वत्र अर्थात् राजा राजानौ इति वा यज्वा यज्वानौ इति वा सर्वत्र सर्वनामस्थाने चासम्बुद्धौ इत्यनेन सर्वनामस्थाने परे नान्तस्य उपधायः दीर्घः स्यात् इत्यनेन दीर्घः श्रूयते राजन् शब्दः राजा राजानौ राजानः इत्यत्र दीर्घः सर्वत्र भवति पूर्वत्र अधीतेषु शब्देषु अत्र तस्य उपधादीर्घस्य कश्चन नियमः अस्ति इन्हन् पूष अर्यम्णां शौ एतेषां चतुर्णाम् इन् इन्नन्तानां हन् हन् धातोः पूषा पूषन् शब्दस्य अर्यमण अर्यम्णाम् अर्यमन् शब्दस्य च शौ षि इत्येतस्मिन् परे एव उपधादीर्घः षि सर्वपुंसकलिङ्गे षि सर्वनामस्थानं षि इत्यस्य सर्वनामस्थानमस्ति तस्मिन् पदे एव उपधादीर्घः भवति अन्येषु सर्वनामस्थानेषु न भवति इति उच्यते
तेन किं भवति तत्र हन् सु इति स्थिते उपधानदीर्घः न स्यात् इति स्थितिः तदा पुनः विशेषेण सौच इति सूत्रम् अस्ति तेन उपधानदीर्घः विधीयते अर्थात् शौ परे सौ परे च उपधानदीर्घः भवति अनेन सुप्रत्यये परे एव उपधानदीर्घः वृत्रहन् सु वृत्रहान् सु इति भवति उपधानदीर्घे ततः सुलोपे नलोपे वृत्रः इति रूपम् अन्येषु सर्वनामस्थानेषु औ जस् अम् औ इत्यादिषु उपधादीर्घः न भवति वृत्रहणौ वृत्रहणः इति सर्वत्र ह्रस्वः एव श्रूयते एकादुत्तरपदेणः इति सूत्रेण णत्वं भवति वृत्रहन् इत्यस्ति पूर्वपदे निमित्तमस्ति रेफः उत्तरपदे नकारः समानपदत्वाभावात् अट्कुप्वाङ्नु व्यवायेऽपि इति न प्राप्नोति तदा एकाज् उत्तरपदे नः नः इति उच्यते एकाज् उत्तरपदं यस्य यत्र तस्मिन् समासे यत्र समासे उत्तरपदम् एकाज् भवति वृत्रं हतवान् इति उपपदसमासः वृत्र हन् इत्यस्ति हन् इति एकाच् अस्ति एकाच् उत्तरपदं तस्मिन् समासे पूर्वपदस्थात् निमित्तात् परस्य सो निमित्तं पूर्वपदे भवेत् रेफः वृत्र इति पूर्वपदे अस्ति प्रातिपदिकान्त नुम् विभक्तिस्थस्य नस्य नकारः प्रातिपदिकस्य अन्ते भवेत् नुम् नुमः नकारः भवेत् अथवा विभक्तेः नकारः भवेत् अत्र तु प्रातिपदिकान्ते नकारः अस्ति तादृशस्य नकारस्य नित्यं णत्वं भवति इत्यनेन णत्वे कृते वृत्रहणौ वृत्रहणः वृत्रहणं वृत्रहणौ इति जातम् शस् प्रत्यये वृत्रहन् अस् इत्यस्ति भसंज्ञायाम् अल्लोपो नः इत्यनेन अल्लोपो भवति वृत्रह् न् अस् ततः होहन्तेर्णिन्नेषु इति सूत्रम् हन्तेः हकारस्य कुत्वं स्यात् ङिति णिति च प्रत्यये नकारे च परे ङितिप्रत्यये परे णितिप्रत्यये परे तथैव नकारे परे हन्तेः हकारस्य कुत्वं भवति कुत्वम् इत्यनेन वर्गचतुर्थः घकारः आदेशो भवति तेन वृत्रघ् न् अस् वृत्वे विसर्गे कृते वृत्रघ्नस् वृत्रघ्नः इति रूपम् वृत्रहणं वृत्रहणौ वृत्रघ्नः अत्र प्रश्नः अत्रापि एकाजुत्तरपदेणः इति णत्वं भवेत् किल इति प्रश्नः सो नियमाः तथैव सन्ति पूर्वपदस्थात् निमित्तात् परस्य नकारस्य रेफः पूर्वपदे अस्ति नकारः उत्तरपदे अस्ति प्रातिपदिकान्ते नकारः अस्ति सर्वे नियमाः यथा वृत्रहणौ इत्यत्र अस्ति तथैव अत्रापि सन्ति किमर्थम् अत्र णत्वं न भवति इति प्रश्नः णत्वनिवारणार्थं कश्चन उपायश्चिन्तनीयः प्रयोगे णत्वं नास्ति इति सत्यं देर् इस् नो णत्व इन् प्रयोग सो हौ डु वि प्रिवेण्ट् दट् णत्व सो फार् दट् देर् इस् संथिङ्ग् विच् नीड्स् टु बि डन् And unfortunately, there is nothing which Panini has directly told to prevent Natva here. So, Kashchana Upayaha Ashriyate Yoga Vibhagaha Iti. Okay. Before that, there is a doubt arise that there is no Ekat. Once Dakara is lost, it is not Ekat. So the ekaj does not refer to the current condition of the particle. Ekaj uttarapadam yasmin samase. In the samasa, as long as there is the uttarapada is ekaj, right? Samasaha atrapi vritram hatavan vritra han ityeta yoreva samasaha. अत्रापि समासे उत्तरपदस्य एकाच्त्वम् अस्ति सो इदानीम् अल्लोपे कृतेपि इदानीं तस्य परिगणनं नास्ति सो एस् लाङ्ग् एस् द समास वेन् वि आर् डूङ्ग् द समास वि टेक् इस् देर् एकाच् उत्तरपद इस् एकाच् आर् नाट् ओके
सो किं करणीयम् इति प्रश्नः योगविभागः इति कश्चन उपायः आश्रियते योगविभागः पूर्वमपि कदाचित् अधीतः विसीनियोगविभागः I'm sure we have seen somewhere, but maybe not directly. We haven't studied a sutra which is split. I don't remember. Anyway, yoga vibhaga. Yoga ha, mama. Yes. Yeah. We saw yoga vibhaga. Huh? Right. We saw yoga vibhaga process in Uyya Hu, right? In the sutra, in the first adhyaya, first pada. Uyya Hu. Uyaha and U, right. Pragrahe Samya Sutra. Uya U so was a single sutra, so we split that into Uyaha and U. Right? So Yoga Vibhagaha, Yogaha Nama Sutram, Sutrasya Chedaha Kriyate. So what was a single sutra is being split into two sutras for some purpose. I mean, we do not do it. Bhashyakarena Yoga Vibhagaha Kriyate. Kadachit Kimapi Prayojanam Manasi Nidhaya. इदानीं तथैव कृतं हन्ते रत्पूर्वस्य इति सूत्रम् अस्ति सो हन्ते रत्पूर्वस्य इति सूत्रम् अष्टमाध्याये चतुर्थपादे द्वाविंशतितमं सूत्रम् सो इट् हेस् बीन् स्प्लिट् इण्टु टु हन्तेः इति एकं सूत्रम् अत्पूर्वस्य इति अपरं सूत्रम् इति कृतमस्ति योगविभागः कृतः किमर्थम् इति पश्यामः हन्तेः इति सूत्रं प्रथमं सूत्रम् एकमेव पदं भवति णत्वप्रकरणे भवति इदं सूत्रं रषाभ्यां नोणसमानपदे इत्यतः नोणः इति अनुवर्तते उपसर्गादसमासेऽपि णोपदेशस्य इत्यतः उपसर्गात् इति अनुवर्तते कोऽर्थः उपसर्गस्थात् निमित्तात् परस्य हन्तेः नस्य णत्वं स्यात् उपसर्गः सर्वदा भिन्नं पदं भवति सो उपसर्गास् हव् अ पदत्व बै देम्सेल्स् सो उपसर्गे निमित्तम् अस्ति हन्तेः नकारः इति चेत् समानपदे इति नियमात् णत्वं न स्यात् विशेषतः उच्यते उपसर्गस्थात् निमित्तात् परस्य यदा उपसर्गे निमित्तः अस्ति तस्मात् परस्य हन्तेः नकारस्य णत्वं भवति हनुधातोः नकारस्य स्थाने णत्वं भवति उच्यते उदाहरणं किं प्रहण्यात् इति अस्ति प्र उपसर्गपूर्वकात् हनुधातोः विधिलिङ्गकारः यात् इति प्रत्ययः अस्ति सो उपसर्गे निमित्तं प्र इति उपसर्गे रेफः हनुधातोः अणत्वं भवति इति अस्य सूत्रस्य प्रयोजनम् एतावदेव हन्तेः इति सूत्रेण उपसर्गे निमित्तं भूत्वा हन्तेः नकारः अस्ति चेत् तस्य णत्वं भवति इति उच्यते अग्रिमसूत्रं किमस्ति अत् पूर्वस्य सो इफ् यु नोटिस् बोत् आफ् देम् हेव् द सेम् नम्बर् हन्तेरत् पूर्वस्य इति सूत्रम् इट् हेस् बीन् ब्रोकन् वन् इस् हन्तेः द अदर् इस् अत् पूर्वस्य अत्रापि एकमेव पदमस्ति सर्वम् अनुवर्तते दशाभ्यां नूणः इत्यनेन नूणः इति उपसर्गात् इति हन्तेः इति पूर्वसूत्रमपि अनुवर्तते अस्य सूत्रस्य कोऽर्थः इदं नियमसूत्रम् हन्तेः अत्पूर्वस्यैव नस्य णत्वं नान्यस्य अनुधातोः अकारात् पूर्वस्यैव क्षम्यताम् अकारपूर्वस्यैव सो अनुधातोः नकारात् प्राक् अकारः अस्ति चेत् तादृशस्य नकारस्य णत्वं भवति अन्यस्य न सो वेर् द नकार आफ् Hanudhatu is preceded by the akara, so only there will be anatva and not elsewhere, is what it says. So an example for this sutra is, sorry, there was an example, Praghranti, I think is the example given in the text. हनुधातुः झि प्रत्ययः झि प्रत्ययपरे पुनः तत्र अल्लोपः कृतः अल्लोपे कृते प्र हृ न् अन्ति इत्यस्ति
ओहन्तरणिन्नेषु इत्यनेन नत्वे इह प्रघ् नु अन्ति अत्र पुनः उपसर्गस्थः निमित्तः धातोः नकारे नकारः अस्ति तस्य अकारपूर्वत्वं नास्ति द न इस् नाट् प्रिसीडेड् बै अकार देर्फोर् देर् विल् बि नो नत्व इस् द प्रयोजन फोर् दिस् सूत्र एक्चुअली वेन् वि टेक् टुगेदर् हन्तेर् अत्पूर्वस्य इति सूत्रं यदि एकत्र इफ् वि टेक् इट् टुगेदर् वाट् विल् इट् मीन् उपसर्गस्थात् निमित्तात् परस्य अत्पूर्वस्य हन्तेः नकारस्य अत्वं भवति सो वेन् देर् इस् अ निमित्त इन् उपसर्ग इफ् देर् इस् अ नकार आफ् हन् धातु विच् इस् प्रिसीडेड् बै अ नकार इट् विल् गेट् णत्व is what you would get if you join the sutra. If the sutra is in its total form, then that is the meaning which you get. Using which you can derive both the examples which you have given. The example which is given, being given for hantehe is prahanyat, tatra natvam bhavet. Asya sutrasya, vastataha hanterat purvasya iti sutrasya udaharana dvayam apekshete. Hantehe iti sutrasya kim udaharanam prahanyat. Prahanyat ityatra natvam bhavet. Praghananti ityatra natvam na bhavet. Okay, so that is the purpose of this sutra, to ensure there is natva in prahanyat and there is no natva in pragnanti. So what Panini said, hantehe atpurvasya. So atpurvasya hantehe nakarasya natvam bhavati. So tena prahanyat ityatra bhavati, akara purvatvam asti nakarasya, pragnanti ityatra na bhavati. So whether it is two sutras or one sutra, you are achieving the objective. So what is the point of yoga vibhaga? क्वेश्चन योगविभागसामर्थ्यात् अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति न्यायं बाधित्वा एकाजुत्तरपदेणः इति नत्वमपि निवर्तते सो द थिङ्ग् इस् व्हेनेवर् देर् इस् अ नियम ओके नियमसूत्र आर् सेवन् देर् इस् अन् अपवादसूत्र आर् सम् सूत्र विच् इस् ओवर् रूलिङ्ग् सम् अदर् सूत्र So vidhi or pratishedha. I mean, if there is already a nishedha and a vidhi is being made, or if there is already a vidhi and a pratishedha being made, anantarasya bhavati. That vidhi or pratishedha will apply only to the sutra which is immediately or which is the closest to the pratishedha sutra. For example, if there is a sutra, vidhi sutra, if there are two vidhi sutras, okay. विधिसूत्रद्वयम् अस्ति ततः प्रतिषेधः उच्यते तदा किं भवति अनन्तरस्य विधिसूत्रस्यैव प्रतिषेधो भवति अनन्तरस्य नाम अस्मात् प्रतिषेधसूत्र से लेट् से द फस्ट् सूत्र इस् अ विधिसूत्र एण्ड् देन् देर् इस् सम् एय्थ् सूत्र इस् अनदर् विधिसूत्र एण्ड् से फिफ्टीन्त् इस् अ प्रतिषेधसूत्र सो देर् आर् त्री सूत्रस् वन् एय्ट् एण्ड् फिफ्टीन् एकं प्रथमं विधिसूत्रम् अष्टममपि विधिसूत्रं पञ्चदशं निषेधसूत्रम् इति चिन्तयामः कस्मिंश्चित् प्रकरणे लैक् वि हेव् इन् दिस् अणत्वप्रकरण देर् आर् मेनि सूत्रास् स्केटर्ड् वेर् देर् आर् सेवरल् विधिसूत्रास् एण्ड् सेवरल् निषेधसूत्रास् नौ कस्य प्रतिषेधः पञ्चदशसूत्रेण कस्य प्रतिषेधः भवति प्रथमसूत्रस्य भवति वा अष्टमसूत्रस्य भवति वा इति प्रश्ने अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति परिभाषया किं जायते दट् विच् इस् इमीडियट्लि before or after a nishedha sutra will be affected by that nishedha sutra and there is it will not affect the others so as Ravichandran ji says we did it in atogune so is atogune an exception to akasavarna dirghaha or prathamayo purva savarnaha iti prashne sati anantarasya vidhirva bhavati pratishedho va ityanena akasavarna dirghaha ityasyaiva अपवादः न तु प्रथमयोः पूर्वसवर्णः इत्यस्यापि इति उच्यते रैट् सो अतो गुणे इस् 6197 अकसवर्णे दीर्घः इस् 6101 एण्ड् प्रथमयोः पूर्वसवर्णः इस् 102 अतो गुणेन कस्य बाधः भवति इति चेत् अनन्तरस्य ओन्लि द इमीडियट्लि प्रिसीडिङ्ग् आर् फालोयिङ्ग् अनन्तर अन्तरः नाम गेप् अनन्तरः
सो वन विच इमीडिएटली प्रिसीड्स और फॉलोज तत्रैव तस्यैव विधिः भवति अथवा प्रतिषेधः भवति अनंत अंतरस्य सो अन्येषां न भवति सो लॉजिकली हन्तेर अत्पूर्वस्य इत्यस्ति हन्तेः इत्युक्त्वा अत्पूर्वस्य इति नियमः क्रियते सः नियमः कस्य सूत्रस्य इति चेत् हन्तेः इति विहितस्य अनंतस्यैव सो अकॉर्डिंग टू दिस परिभाषा दिस अत्पूर्वस्य शुड बी अ नियम ओनली फॉर हन्तेः व्हिच मींस उपसर्गस्थान निमित्तात् परस्य हन्तेः नस्य णत्वं भवति चेत् अत्पूर्वस्यैव इति नियमः भवेत् इफ हन धातु इज टू गेट एन अत्वा ड्यू टू अ निमित्त इन उपसर्ग देन इट विल गेट ओनली इफ इट इज प्रिसीडेड बाय नकार दट शुड एक्चुअली बी द नियम किंतु तथा नियमः क्रियते चेत् प्रयोजनं नास्ति योग विभागस्य प्रयोजनं नास्ति योग विभागं विनापि तादृशः अर्थः सिद्ध्यति हन्तेरत्पूर्वस्य इति एकमेव सूत्रं भवति चेदपि उपसर्गस्थान निमित्तान् परस्य अत्पूर्वस्यैव हन्तेर्नस्य महत्वं भवति इति नियमः सिद्ध्यति तर्हि योग विभागस्य किं प्रयोजनम् इति प्रश्ने योग विभाग सामर्थ्यात् सो बै जस्ट टू मेक योग विभाग इफेक्टिव अदरवाइज देयर इज नो पॉइंट वेदर इट इज वन सूत्र और टू सूत्रस इफ यू आर गेटिंग द सेम थिंग इट इज वेस्ट अतः योग विभाग सामर्थ्यात् अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति न्यायं बाधित्वा ओवररूलिंग दट परिभाषा एकाजुतरपदेणः इति णत्वमपि निवर्तते सो दिस नियम अप्लाइज नॉट ओनली टू द इमीडिएटली प्रिसीडिंग हन्तेः बट आल्सो टू एकाजुतरपदेणः विच मीन्स इन केस ऑफ एनी णत्वा हन्तेः णत्वं भवति चेत् अत्पूर्वस्यैव भवति हन धातोः नकारस्य णत्वं भवति चेत् अकार पूर्वस्यैव नान्यस्य इति नियमः सार्वत्रिकः सो इट अप्लाइज एज अ जनरल रूल टू ऑल णत्वास एंड नॉट ओनली टू द णत्वा बीइंग मैंडेटेड बाय हन्तेः सो हाउ डू वी गेट सच अ वाइडेंड नियम फॉर दिस इज बिकॉज ऑफ योग विभाग यदि योग विभाग नास्ति तर्हि एकस्मिन् एव विषये अर्थात उपसर्गस्थान निमित्तात् परस्य हन्तेः नस्य विषये एव अत्पूर्वस्य इति नियमः स्यात् योग विभाग सामर्थ्यात् एकाजुत्तरपदेणः इति णत्वमपि अत्पूर्वस्यैव हन्तेः भवति यत्र हन्तेः नकारः अकारपूर्वः नकारात् प्राग् अकारः विद्यते तत्रैव णत्वं भवति इति नियमः क्रियते तेन अस्माकं रुद्रघनः इत्यस्ति घ न इत्यस्ति तत्र अकारपूर्वत्वं नास्ति अतः णत्वं न भवति ओके वाज दिस क्लियर एनी क्वेश्चंस Okay, so that is one question with Vrutraghnaha. There is one more question. Vrutraghnaha ityatra kutvam kritam. Ho hantera nineshu ityanena hakarasya ghakaraha krataha. Nakare pare hakarasya kutvam bhavati ityanena ghakaraha krataha. Tatra akara lopasya sthani vadbhavaha bhavati va iti prashnaha. Alopo naha ityanena अकारस्य लोपः कृतः वृत्रहन् अस् इत्यस्ति अल्लोपो नः इत्यनेन अकारे लुप्ते वृत्रह् न् अस् इति भवति ततः नकारे परे हकारस्य कुत्वे वृत्रघ् न् अस् वृत्रघ्नः इति भवति तत्र कुत्वे कर्तव्ये अल्लोपस्य स्थानिवद्भावः अस्ति वा इति प्रश्नः अचः परस्मिन् पूर्वविधौ इत्यनेन स्थानिवद्भावे सति कुत्वं न स्यात् So if we have sthanivadbhava, kutva will not happen because hakara is not followed immediately by nakara. Madhye akaraha asti chet, kutvam na bhavati. Kuta sthanivadbhava nasti, achah parasmin purva nibdhau. Paranimittaha ajadeha shaha. Shaspratya nimittaha, akarasya loparupaha adeshaha sthanivadbhavati. Sthanibhuta dajaha akarat purvatvena drishtasya hakarasya kutve kartavya. इति स्थानिवद्भावः भवेत् किल इति प्रश्ने
नकारे परे कुत्व विधि सामर्थ्यात्। सी द सूत्र सेज हन्ते हे हकारस्य नीति नीति नकारे परे कुत्वं भवति इति उच्यते। नाउ ऑलवेज हन्ति द हकार ऑफ हन धातु कैन बी फॉलोड बाय नकार ओनली इफ देयर इज अलोप अलोपे कृते एव हकारस्य नकार परत्वं सिद्ध्यति। हन इत्यत्र हकार अकार नकारस्सन्ति यदा अकारः लुप्यते तदैव हकारस्य नकार परत्वं सिद्ध्यति। यदि सर्वत्र अलोपः स्थानिवद्भावेन आनीयते तर्हि नकारे परे कुत्वम् इत्यस्य कुत्र उदाहरणं स्यात्। सो वी विल नॉट बी एबल टू शो एन एग्जांपल फॉर हो हन्तेर निन्नेषु इन केस ऑफ नकार। हन्तेः हकारस्य नकारे परे कुत्वं भवति इत्यस्य उदाहरणं प्रदर्शयितुं न शक्नुमः। किमर्थं सर्वत्र अलोपे कृते एव हकारस्य नकारपरकत्वं सिद्ध्यति। यदि सर्वत्र अलोपस्य स्थानिवद्भावः स्यात् तर्हि सूत्रस्य उदाहरणमेव न स्यात्। सूत्रस्य नाम नेषु नकारे परे कुत्वम् इत्यस्य उदाहरणं न स्यात्। अतः नकारे परे कुत्वविधि सामर्थ्यात् नकारे परे कुत्वं विधीयते इत्येतदेव ज्ञापयति। अस्मिन् विषये अलोपस्य स्थानिवद्भावः नास्ति। वृत्रघ्नः फाइनली वी अरेव्ड एट द रूप वृत्रघ्नः। णत्वं भवति वा न वा इति प्रश्नः न भवति इति उत्तरम्। हन्ते रत्पूर्वस्य इत्यत्र योगविभागात् अत्पूर्वस्य इति नियमः क्रियते णत्वस्य। हन्तेः हकारस्य यदि णत्वं भवति तर्हि अकारपूर्वस्यैव इति नियमः क्रियते तेन णत्वं वारितम्। अल्लोपः अल्लोपस्य स्थानिवद्भावः आशङ्कितः कुत्वविधि सामर्थ्यादेव सोऽपि वारितः। वृत्रहणं वृत्रहणौ वृत्रघ्नः यत् वृत्रघ्नः इत्यादौ वैकल्पिकं नत्वं माधवेन उक्तं तद् भाष्यवार्तिकविरुद्धम्। माधवाचार्यः माधवीया धातुवृत्तिः इति ग्रन्थः विद्यते अत्यन्तं प्रसिद्धः प्रामाणिकश्च। सो देयर इस् वन् ग्रन्थ माधव इस् द आथर् आफ् धातुवृत्ति। सो इन् धातुवृत्ति हि टेक्स् अप् मेनी सूत्रास् विच् आर् कन्सर्न्ड् वित् धातुस् एण्ड् हि गिव्स् एक्साम्पल्स् एण्ड् हि टाक्स् अबौट् इट्। सो माधव सेस् वृत्रघ्नः इत्यादौ विकल्पेन णत्वं भवति इति उच्यते। सो केन इत्यादि अत्र अनोक्तं दीक्षितैः। सो हि कम्स् टु द कन्क्लूशन् दट् इन् वृत्रघ्नः देर् केन् बि एन् आप्शनल् णत्व तत् भाष्यवार्तिकविरुद्धम्। सो दीक्षित सेस् अ सिङ्गल् थिङ्ग् इट् इस् अगेन्स्ट् भाष्य एण्ड् वार्तिक। ओके सो अस्माकं मुनित्रयं प्रमाणं वाट् एवर् इस् सेड् इन् सूत्र वार्तिक भाष्य इस् द अथारिटि। सो भाष्य विरुद्धम् इति चेत् न स्वीक्रियते प्रामाणिकैः न स्वीक्रियते इत्येव अर्थः। वृत्रघ्नः इति णत्वं न भवति इत्येव सिद्धान्तः। वृत्रहन् शब्दः वृत्रः वृत्रहणौ वृत्रहणः इत्यादि सर्वनामस्थाने परे इन्हन् पूषार्यम्णां शौ इति नियमात् न उपधादीर्घः। शावेव उपधादीर्घः इत्युक्तत्वात् अत्र क्वापि उपधादीर्घः न भवति। सुप्रत्यये परे तु सौच इति विशेषेण उक्तत्वात् दीर्घः वृत्रः इति श्रूयते तत्र नास्ति। शस्प्रभृतिषु अजादिषु यत्र भसंज्ञा अस्ति तत्र अल्लोपे कृते होहन्तेरनिन्देषु इत्यनेन कुत्वे वृत्रघ्नः वृत्रघ्ना वृत्रघ्ने इत्यादीनि रूपाणि। सप्तमी एकवचने ङौ विभाषाङिष्योः इत्यनेन विकल्पेन अल्लोपः अल्लोपे कृते कुत्वे वृत्रघ्नि इति रूपम्। अल्लोपाभावे नत्वं भवति वृत्रहणि। हलादिषु प्रत्ययेषु तु किं वृत्रहन् भ्यां नलोपः प्रातिपदिकान्तस्य इति नलोपः भवति। अल्लोपभिन्नेषु रूपेषु एकाचित्रपदेणः इति णत्वम् यत्र अल्लोपः नास्ति तत्रैव णत्वं वृत्रहणौ वृत्रहणः अत्रापि वृत्रहणि इति। अल्लोपे कृते तु अत्पूर्वस्य इति नियमात् हन्तेरत्पूर्वस्य इत्यत्र योगं भित्त्वा अत्पूर्वस्य इति नियमः कृतः तेन णत्वं न भवति इत्यर्थः। एनी क्वेश्चन्स्?
Is this yoga vibhaga done by Ishidhar or is it done by Bhashyakara? No, no, no. Bhashyakara. Bhashyakara is not created. सन्देशरामः एवं शान्यन् यशस्विन् अर्यमन् पूषन् इति उच्यते. शान्यन् शाङ्गम् अस्य अस्ति इति शाङ्गी इति रूपम्. शाङ्गी इस् अनदर् नेम् आफ् लार्ड् विष्णु. विष्णोः परं नाम शाङ्गम् इति धनुः. विष्णोः धनुषः शाङ्गम् इति नाम. शाङ्गम् अस्य अस्ति इत्यर्थे शाङ्ग इति प्रातिपदिकात् अत इनिठनौ इति सूत्रेण दद्धितः मतुवर्थः. अस्य अस्ति तदस्य अस्ति इति मतुवस्य मतुवः अर्थः. तस्मिन् अर्थे इनि प्रत्ययः. स्वशाङ्ग इनि इति भवति. यस्य इनि इत्यत्र इकारस्य संज्ञा इन् इत्येव प्रत्ययः. शाङ्ग इत्यत्र अकारस्य यस्य च इति लोपे शाङ्गिन् इति प्रातिपदिकम्. इनन्तत्वात् इन् हन् पोष अर्यम्णाम् इति उच्यते. सो तत्र अन्येषाम् उदाहरणं प्रदीयते इदानीं. सो हि इस् टेकिङ्ग् इन् हन् पोष अर्यम्णां शौ एण्ड् गिविङ्ग् अदर् एक्साम्पल्स् फार् इट्. सो इन्नन्तम् अस्ति शाङ्गिन् शब्दः. इन्नन्तत्वात् सौ एव उपधादीर्घः. सो शौ तेन सूत्रेण शौ उपधादीर्घः. सौ च इति सूत्रेण सुप्रत्यये परे. सिन्स् वी आर् डीलिङ्ग् वित् पुल्लिङ्गस् वी विल् नाट् मीट् शी हियर्. नपुंसकलिङ्गे एव शि इत्यस्य. पुल्लिङ्गे तु केवलं सुप्रत्यये परे सौ च इत्यनेन उपधादीर्घः भवति. अन्यत्र सर्वनामस्थानेषु तेन नियमेन इन्हन् पूषार्यमांशौ इति नियमात् उपधादीर्घः नास्ति. अण्ड् अल्लोपस्य प्रसक्तिरेव नास्ति अस्मिन् पदे. शाङ्गि शाङ्गिन् अकारः नास्ति. अन् इति नास्ति. यद्यपि नकारान्तं प्रातिपदिकम् अन् इति नास्ति. सो इस् द फस्ट् प्रातिपदिक वेर् वि आर् सीङ्ग् दट् देर् इस् नो अकार इन् द प्रातिपदिक. सो फार् वाट् एवर् वि सा राजन् प्रतिदिवन् यज्वन् ब्रह्मन् वृत्रहन् सर्वत्र अकारः अस्ति. अत्र तु अकारः नास्ति. अतः अल्लोपस्य प्रसक्तिरेव नास्ति. कथं भवति? शाङ्गी शाङ्गिणौ शाङ्गिणः. सो दिस् इस् नो वै गुणि गुणिनौ गुणिनः. दण्डी दण्डिनौ दण्डिनः. देर् आर् लाट्स् आफ् इन्नन्त वर्ड्स् इन् संस्कृत. धनी धनिनौ धनिनः. सर्वत्र इन्नन्तत्वमस्ति. सर्वेषु शब्देषु सर्वनामस्थाने परे उपधादीर्घः नास्ति. सो शाङ्गिणौ शाङ्गिणः इति ह्रस्वः एव श्रूयते. केवलं सुप्रत्यये परे सौच इत्यनेन उपधादीर्घः शाङ्गी इति अस्ति. सो शस्प्रत्ययादारभ्य कार्यं नास्ति विशिष्य. शाङ्गिणः शाङ्गिन् भ्यां हलादिषु तु नकारलोपः भवति. विशिष्टं कार्यं किमपि नास्ति. अत्र रेफः अस्ति इत्यतः अट्कुप्वाङ्गं व्यवायेपि इति णत्वमपि भवति. यत्र नकारः अस्ति तस्य णत्वमपि अस्ति. तावदेव. सो देर् इस् नथिङ्ग् स्पेशल् अबौट् दिस् except that the sutra inhan pusharyam nam shau applies. Somewhere to here should it be shargi su or shargi shu? Adesha pratyayo, what did it apply here? Sorry. Yeah, yeah, it will apply. I'm sorry, this is a shang guni shu shakara. It's a typing mistake on because nalopa is siddha for adesha pratyayo. So there's a big discussion in the Bala Manorama in Dandin when you did the Dandin. So he talks about this. That's why I was curious to find Dandin. When you do that no na, so there he said it won't be. So that's why I was asking.
Oh, okay. Okay. Yeah, there is natva, I mean, there is shatva here. Shangishu. Itteva rupam. Gunishu. There is a famous saying. Gunaha puja sthanam gunishu nachalingan nachavayaha. So gunaha puja sthanam, so in any person it has the quality which should be worshipped or should be respected. Gunishu, among people who have good qualities, nachalingam nachavayaha. You should not look at things like gender or age. So even if it is a young boy, or even if it is some whoever is telling, if it is right, you should take it. So it's okay. So it is shatva is there. The question is nalopa siddha or asiddha? So nalopa is siddha for shatva. Shatvam bhavati shangishu maya dosha kritah. Yashasvin yashasya asti ityarthe asmaya medha srajo vinihi. इति सूत्रेण विनि प्रत्ययः वी हैव यशस एंड विन यशस्विन इत्यस्ति प्रश्नः अत्र इन्हं पोषार्यं नामशौ इति नियमः प्रवर्तते वा न वा सो कैन विन बी कंसीडर्ड एज इन और नॉट इज अ क्वेश्चन किमर्थं प्रश्नः इति चेत् सो अर्थवद् ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषा अस्ति अर्थवद् ग्रहणे यत्र अर्थवतः ग्रहणस्य संभवः अस्ति तत्र अनर्थकस्य ग्रहणं नास्ति इति परिभाषा विद्यते सो वेरेवर देयर इज अ पॉसिबिलिटी ऑफ एनीथिंग इंडिकेटेड इन द सूत्र बीइंग अर्थवत् हैविंग एन अर्थ यू शुड टेक द वन विच कैरीज मीनिंग एंड नॉट अ पार्ट ऑफ समथिंग एल्स ओके सो वी This comes again. The Gyanpaka for this is a sutra where he says Raja and Bharaja. Okay. Raja dhatoho kimapi karyam medhi uchyate. Tarhi Bharaja dhatoho yaha Raj iti tasya nabhavati iti asya Gyanpakam. We have already seen this earlier. So if there is something being told for Raj, will it apply for Bharaj is a question. Bharaja also has Raj as a part of it. Now, The Raj Dhatu itself is Arthavat. It has carries a meaning. Hindu Bhraj Ityasya Ekadeshaha Yaha Raj Tasya Arthavatvam Nasti. Only the entire Bhraj carries a meaning and the Raj part of Bhraj does not have a meaning. So, Arthavat Grahane Anarthakasya Grahanam Nabhavati. Tada Kim Grahitavyam Kevalam Arthavat Yaha Arthavan Yaha Raj Iti Shabda Swarupa. शब्दः तस्यैव ग्रहणं भवति भ्राज इत्यस्य ग्रहणं नास्ति इति इयं परिभाषा वदति अर्थवद् ग्रहणे अनर्थकस्य ग्रहणं नास्ति इदानीम् अत्रापि इन् विन् इत्यस्ति इन् हन्पूषार्यं नामशौ इति उच्यते सो इन् इन् इति प्रत्यये एज़ वी सॉ इन् शाङ्गिन् इन् इत्येव प्रत्ययः अस्ति तस्मिन् प्रत्यये इन् इत्यस्य अर्थवत्वम् अस्ति विन् इत्यत्र तु पूर्णं विन् इत्यत्र सेव अर्थवत्वं केवलं इन् इत्यस्य अर्थवत्वं नास्ति सो द पार्ट इन् पार्ट ऑफ विन् डज नॉट कैरी अ मीनिंग ऑफ इट्स ओन वेयर एज व्हेन इट इज इन् प्रत्यय इटसेल्फ देयर इज अ मीनिंग अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषया इन्हन् पुरुषार्यं नामशौ इत्यत्र केवलस्य इन् प्रत्ययस्यैव ग्रहणं स्यात् विन् इत्यस्य ग्रहणं न स्यात् तदा किमुच्यते इयं परिभाषा एनां परिभाषां बाधित्वा अन्या परिभाषा विद्यते अनिनस्मन् ग्रहणानि अर्थवता च अनर्थकेन च परन्तविधिं प्रयोजयन्ति अन् इन् अस् मन् ग्रहणानि सो वेर फॉर दीस फोर सो द यूजुअल परिभाषा द जनरल परिभाषा इज अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् किन्तु अन् इन् अस् मन् ग्रहणानि वेर एवर द सूत्रकार इन अ सूत्र टेक्स अप अन इन अस और मन एतेषां ग्रहणं यत्र अस्ति तत्र अर्थवता च अनर्थकेन च तदंत विधिं प्रयोजयति अर्थवता अपि तदंत विधिर् भवति अनर्थकेन अपि तदंत विधिः भवति इति परिभाषा सो दिस इज अ परिभाषा व्हिच एक्ट्स एज एन एक्सेप्शन टू अर्थवद् ग्रहणे नानर्थकस्य ग्रहणं सो दिस
that is a general paribhasha, and this is an exception. It says, in case of an, in, as, and man, whether it is arthavat or anarthaka, you can still take it up. अर्थात अत्र इन्नन्तानां विषये इन्हन् पोषण इत्यादि उच्यते. सो यत्र इन् केवलः इन् इति अर्थवत् भवति तत्रापि अयं नियमः भवति. विन् इत्यत्र इनः अनर्थकत्वेपि भवति. सो अत एव उच्यते यशस्विन् इति विन् प्रत्यये इनः अनर्थकत्वेपि. इवन् दो इन् पार्ट् आफ् यशस्विन् विन् इस् अनर्थक, इन्हन् इत्यत्र ग्रहणं भवत्येव. इन्हन् पुषार्यं नाम शौ इत्यनेन इन्हन्तानां शावेव उपधानदीर्घः इति उच्यते. तत्र अस्यापि ग्रहणं भवति. किमर्थम्? अनिनस्वन् ग्रहणानि अर्थवता च अनर्थकेन च तदन्तविधिं प्रयोजयन्ति इति वचनात् एवमुक्तम् इति कारणेन इनः अपि ग्रहणमस्ति विनः अपि ग्रहणम् अस्ति. तदा किं भवति? यशस्विन् शब्दस्य रूपाणि शाङ्गिन् इत्यस्य यथा तथैव भवन्ति. सौ उपधादीर्घः, अन्येषु सर्वनामस्थानेषु उपधादीर्घः नास्ति. शसादिषु अजादौ प्रत्यये किमपि कार्यं नास्ति. हलादिप्रत्यये नकारस्य लोपः. इत्येतानि कार्याणि. नत्वं न भवति शाङ्गिणौ शागिणः इति नत्वं. यशस्विन् इत्यत्र तु नत्वस्य निमित्तं नास्ति. सो यशस्वी, यशस्विनौ, यशस्विनः इत्यादि. सो उपधादीर्घः नास्ति. सौ तु उपधादीर्घः भवति. दीक्षितैः उक्तम् एवं शाङ्गिन् शाङ्गी यशस्विन् अर्यमन् पूषन् अर्यम्णि अर्यमणि इति उच्यते. अर्यमन् शब्दः. सो दिस् अगेन् विल् गो बेक् टु लैक् वृत्रहन् वृत्रः वृत्रहणौ वृत्रहणः इतिवत् अर्यमा अर्यमणौ अर्यमणः. सो प्रत्यये उपधादीर्घः अन्यत्र नास्ति. अल्लोपः भवति. सो दिस् एस् अ नकार अल्लोपो नः इत्यनेन अल्लोपः भवति. ङि प्रत्यये विभाषाङिष्योः इति वा अल्लोपः. So with just a single example, he tells everything. Dikshitar is covering everything. He shows that there is allopa. He shows there is a vaikalpika allopa in ni. Natvam asti. Arepaha asti ityataha. Atkupangnamyava epi iti natvam bhavati. Aryamni aryamani. Evam pushni pusham pushani. Shabdaha tatrapi evam eva. Pusha pushanau pushanaha. Iti bhavati. So Aryaman and Pushan are both similar. So Sarvanama sthane pare inhan Pusha Aryamnam iti uktatvat upadhadirgha nasti. Supratyaye pare saucha iti dirghaha. Shasprabhratishu ajadishu pratyayeshu alloponaha iti bhavati. सप्तम्येकवचने तु विभाषाङिष्योः इति भवति. नलोपः अस्ति. अट्कुपाङ्गमेवायेपि इत्यनेन नत्वं. पूषन् इत्यत्रापि भवति. षकारः अस्ति रषाभ्यां रेफः अथवा षकारः अस्ति चेत्. सो सोऽपि तथैव पूषा पूषणौ पूषणः इत्यादीनि रूपाणि. एनि क्वश्चन्स्? Aryaman and Pushan are paryayas for Surya. Sura Surya Aryamaditya Dvadashatma Divakaraha Ityali Amaraha. So Aryaman iti Suryasya evam Pushan ityapi Suryasya paryayapadam. Any questions? Is Arya from Arya?
सर्वमपि आर्य आर्य सर्वाणि पदानि ऋ इति धातोः भवन्ति। ऋ गतौ इति धातुः गत तस्य धातोः भिन्नेषु प्रत्ययेषु परेषु। सो देयर आर डिफरेंट प्रत्ययस् विच आर डन। सो इफ यू हैव अ वृद्धि इट बिकम्स आर्य। ऋ इत्यस्य वृद्धौ आर्य इति भवति। ऋ इत्यस्य वृद्धौ आर्य इति भवति। सो आर्य इटसेल्फ इज डिपेंडिंग ऑन द नियत प्रत्यय फॉर ऋ and arya is yat pratyaya for r, but aryaman is again different. Aryaman could be the same nishpati. I do not know the exact nishpati for aryaman, but arya and arya are both from r dhatu. Rigatau atyapi tathaiva syat sarati iti suryaha iti uchyate tathaiva ruchyati iti aryaman iti bhavet. I have to look it up. I don't know the exact nishpati of aryaman. Okay, we'll stop here. Shwaha Pashyamaha. Enakshara Samam Nayam Adhigamya Maheshwarat Kritsnam Vyakaranam Proktam Tasmai Paninaye Namaha. Vakyakaram Vararuchim Bhashrakaram Patanjalim Paninim Sutrakaram Japranatasmim Nitrayam Manitrayam Namaskritya Tadukti Paribhavyacha Vyakarana Siddhanta Kaumudiyam Virachyate. The organizer